नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ॐ हृत्पद्ममासनं दद्यात् सहस्रारच्युतामृतैः वाद्यं शरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत् तेन अमृतेन आचमनीयं स्नानीयं तेन च स्मृतम् आकाशतत्त्वं वस्त्रं स्यात् गन्धः स्यात् गन्धतत्त्वकम् चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्थं नैवेद्यं स्यात् सुधाम्बुधिः अनागतत्वनिर्घण्टात् वायुतत्त्वं च चामरम् सहस्रारं भवेच्छत्रं सप्ततत्त्वं च गीतकम् नृत्यमिन्द्रियकर्माणि साञ्चल्यं मनसस्तथा सुमेखलां पद्ममालां पुष्पं नानाविधं ददा अमायाद्यैर्भावपुष्पैः अर्चयेत् भावकोशरम् अमायम् अनहङ्कारम् अराहम् अमदं तथा अमोघगं मदम्बं च अद्वेषाक्षौभगौ दता अमत्सर्यम् अलोभं च दशपुष्पं विदुर्बुधा अहिंसा परमं पुष्पं पुष्पमिन्द्रियनिग्रहः दयापुष्पं क्षमापुष्पं ज्ञानपुष्पं च पञ्चमम् इति पञ्चदशैः भावपुष्पैः सम्पूजयेत् सद्गुरुम्। एतद्वाद्यं श्रीगुरवे नमः। ॐ ह्रीं एष अर्घ्यः श्रीगुरवे नमः। ॐ ह्रीं इदम् आचमनीयं श्रीगुरवे नमः। इदं स्नानीयं श्रीगुरवे नमः। ॐ ह्रीं इदं वस्त्रं श्रीगुरवे नमः। ॐ ह्रीं एष गन्धः श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनपुष्पं श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनबिल्वपत्रं श्रीगुरवे नमः। ॐ ह्रीं एष धूपः श्रीगुरवे नमः। ॐ ह्रीं एष दीपः श्रीगुरवे नमः। ॐ ह्रीं इदं शोभकर्णनैवेद्यं श्रीगुरवे नमः। ॐ
इतं पुनराचमनीयं श्रीगुरवे नमः। आरात्रिकं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरात्रिकं समर्पयामि सद्गुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलिं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। ॐ अनेकजन्मसम्प्राप्तकर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्री गुरवे नमः। ॐ मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरो ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ॐ ईश्वरो गुरुरात्मेति मूर्तिभेदविवाहिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ॐ हृत्पद्ममासनं दद्यात् सहस्रारच्युतामृतैः पाद्यं शरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत् तेन अमृतेन आचमनीयं स्नानीयं तेन च स्मृतम् आकाशतत्त्वं वस्त्रं स्यात् गन्धस्यात् गन्धतत्त्वकम् चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्तं नैवेद्यं स्यात् सुधाम्बुधिः अनागतत्वनिर्घण्टात् वायुतत्त्वं च चामरं सहस्रारं भवेच्छत्रं सप्ततत्त्वं च गीतकम् नृत्यमिन्द्रियकर्माणि साञ्चल्यं मनसस्तथा सुमेखलां पद्ममालां पुष्पं नानाविधं तथा अमायाद्यैर्भावपुष्पैः
अर्चयेद्भावकोशरम् अमायम् अनहङ्कारम् अराहम् अमदं तथा अमोघगम् अदम्बं च अद्वेषाक्षौभगौदता अमत्सर्यम् अलोभं च दशपुष्पं विदुर्बुधा अहिंसा परमं पुष्पं पुष्पमिन्द्रियनिग्रहः दया पुष्पं क्षमा पुष्पं ज्ञानपुष्पं च पञ्चमम् इति पञ्चदशैः भावपुष्पैः सम्पूजयेत् सद्गुरुम्। एतद्वाद्यं श्रीगुरवे नमः। ॐ ह्रीं एष अद्यः श्रीगुरवे नमः। ॐ ह्रीं इदम् आचमनीयं श्रीगुरवे नमः। इदं स्नानीयं श्रीगुरवे नमः। ॐ ह्रीं इदं वस्त्रं श्रीगुरवे नमः। ॐ ह्रीं एष गन्धः श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनपुष्पं श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनबिल्वपत्रं श्रीगुरवे नमः। ॐ ह्रीं एष धूपः श्रीगुरवे नमः। ॐ ह्रीं एष दीपः श्रीगुरवे नमः। ॐ ह्रीं इदं सोपकरणनैवेद्यं श्रीगुरवे नमः। ॐ ह्रीं इदं बाणार्तोदकं श्रीगुरवे नमः। ॐ ह्रीं इदं पुनराचमनीयं श्रीगुरवे नमः। आरात्रिकम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरात्रिकं समर्पयामि सद्गुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलिं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। ॐ अनेकजन्मसम्प्राप्तकर्मबन्धविदाहिने आत्मज्ञानप्रदानेन
श्री गुरवे नमः ॐ मन्नाथ श्री जगन्नाथो मद्गुरु श्री जगद्गुरो ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः ॐ ईश्वरो गुरुरात्मेति मूर्तिभेदविवाहिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः ॐ नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ॐ हृद्पद्ममासनं दद्यात् सहस्रारच्युतामृतैः पाद्यं शरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत् तेन अमृतेन आचमनीयं स्नानीयं तेन च स्मृतम् आकाशतत्त्वं वस्त्रं स्यात् गन्धः स्यात् गन्धतत्त्वकम् चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्थं नैवेद्यं स्यात् सुधाम्बुधिः अनागतत्वनिर्घण्टात् वायुतत्त्वं च चामरम् सहस्रारं भवेच्छत्रं सप्ततत्त्वं च गीतकम् नृत्यमिन्द्रियकर्माणि साञ्चल्यं मनसस्तथा सुमेखलां पद्ममालां पुष्पं नानाविधं तथा अमायाद्यैर्भावपुष्पैः अर्चयेत् भावकोशरम् अमायम् अनहङ्कारम् अराहम् अमदं तथा अमोघगं मदम्बं च अद्वेषक्षौभगौ तथा अमात्सर्यम् अलोभं च दशपुष्पं विदुर्बुधा अहिंसा परमं पुष्पं पुष्पमिन्द्रियनिग्रहः दयापुष्पं क्षमापुष्पं ज्ञानपुष्पं च पञ्चमम् इति पञ्चदशैः भावपुष्पैः सम्पूजयेत् सद्गुरुम्। एतद्वाद्यं श्रीगुरवे नमः। ॐ ह्रीं एष अर्घ्यः श्रीगुरवे नमः। ॐ ह्रीं इदम् आचमनीयं श्रीगुरवे नमः। इदं स्नानीयं श्रीगुरवे नमः। ॐ ह्रीं इदं वस्त्रं श्रीगुरवे नमः। ॐ ह्रीं एष गन्धः श्रीगुरवे नमः। ॐ
पुष्पं श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनबिल्वपत्रं श्रीगुरवे नमः। ॐ ह्रीं एष धूपः श्रीगुरवे नमः। ॐ ह्रीं एष दीपः श्रीगुरवे नमः। ॐ ह्रीं इदं सोपकरणनैवेद्यं श्रीगुरवे नमः। ॐ ह्रीं इदं बाणार्तोदकं श्रीगुरवे नमः। ॐ ह्रीं इदं पुनराचमनीयं श्रीगुरवे नमः। आरात्रिकं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरात्रिकं समर्पयामि सद्गुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलिं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ॐ अनेकजन्मसम्प्राप्तकर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। ॐ मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरो ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ॐ ईश्वरो गुरुरात्मेति मूर्तिभेदविवाहिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ॐ हृत्पद्ममासनं दद्यात्
सहस्रारच्युतामृतैः वाद्यं शरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत् तेन अमृतेन आचमनीयं स्नानीयं तेन च स्मृतम् आकाशतत्त्वं वस्त्रं स्यात् गन्धस्यात् गन्धतत्त्वकम् चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्थं नैवेद्यं स्यात् सुधाम्बुधिः अनागतत्वनिर्घण्टात् वायुतत्त्वं च चामरम् सहस्रारं भवेच्छत्रं सप्ततत्त्वं च गीतकम् नृत्यमिन्द्रियकर्माणि साञ्चल्यं मनसस्तथा सुमेखलां पद्ममालां पुष्पं नानाविधं ददा अमायाद्यैर्भावपुष्पैः अर्चयेत् भावकोशरम् अमायम् अनहङ्कारम् अराहम् अमदं ददा अमोघगं मदम्बं च अद्वेषाक्षौभगौ दता अमत्सर्यम् अलोभं च दशपुष्पं विदुर्बुधा अहिंसा परमं पुष्पं पुष्पमिन्द्रियनिग्रहः दयापुष्पं क्षमापुष्पं ज्ञानपुष्पं च पञ्चमम् इति पञ्चदशैः भावपुष्पैः सम्पूजयेत् सद्गुरुम् वाद्यं श्रीगुरवे नमः। ॐ ह्रीं एष अर्घ्यः श्रीगुरवे नमः। ॐ ह्रीं इदम् आचमनीयं श्रीगुरवे नमः। इदं स्नानीयं श्रीगुरवे नमः। ॐ ह्रीं इदं वस्त्रं श्रीगुरवे नमः। ॐ ह्रीं एष गन्धः श्रीगुरवे नमः। इदं सच्चन्दनपुष्पं श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनबिल्वपत्रं श्रीगुरवे नमः। ॐ ह्रीं एष धूपः श्रीगुरवे नमः। ॐ ह्रीं एष दीपः श्रीगुरवे नमः। ॐ ह्रीं इदं सोपकरणनैवेद्यं श्रीगुरवे नमः। ॐ ह्रीं इदं बाणार्तोदकं श्रीगुरवे नमः। ॐ ह्रीं इदं पुनराचमनीयं श्रीगुरवे नमः। आरात्रिकं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरात्रिकं
समर्पयामि। सद्गुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलिम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। ॐ अनेकजन्मसम्प्राप्तकर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्री गुरवे नमः। ॐ मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरो ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ॐ ईश्वरो गुरुरात्मेति मूर्तिभेदविवाहिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। ॐ हृत्पद्ममासनं दद्यात् सहस्रारच्युतामृतैः वाद्यं शरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत् तेन अमृतेन आचमनीयं स्नानीयं तेन च स्मृतम् आकाशतत्त्वं वस्त्रं स्यात् गन्धस्यात् गन्धतत्त्वकम् चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्थं नैवेद्यं स्यात् सुधाम्बुधिः अनागतत्वनिर्घण्टात् वायुतत्त्वं च चामरं सहस्रारं भवेच्छत्रं सप्ततत्त्वं च गीतकम् नृत्यमिन्द्रियकर्माणि साञ्चल्यं मनसस्तथा सुमेखलां पद्ममालां पुष्पं नानाविधं ददा अमायाद्यैर्भावपुष्पैः अर्चयेत् भावकोशरम् अमायम् अनहङ्कारम् अराहम् अमदं तथा अमोघगम् अदम्बं च अद्वेषक्षौभगौ दता अमात्सर्यम् अलोभं च दशपुष्पं विदुर्बुधा अहिंसा परमं पुष्पं पुष्पमिन्द्रियनिग्रहः दया पुष्पं क्षमा पुष्पं ज्ञानपुष्पं च पञ्चमम् इति पञ्चदशैर् भावपुष्पैः सम्पूजयेत् सद्गुरुम्। ॐ
नमः। ॐ ह्रीं इदम् आचमनीयं श्रीगुरवे नमः। ॐ ह्रीं इदं स्नानीयं श्रीगुरवे नमः। ॐ ह्रीं इदं वस्त्रं श्रीगुरवे नमः। ॐ ह्रीं एष गन्धः श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनपुष्पं श्रीगुरवे नमः। ॐ ह्रीं इदं सच्चन्दनबिल्वपत्रं श्रीगुरवे नमः। ॐ ह्रीं एष धूपः श्रीगुरवे नमः। ॐ ह्रीं एष दीपः श्रीगुरवे नमः। ॐ ह्रीं इदं सोपकरणनैवेद्यं श्रीगुरवे नमः। ॐ ह्रीं इदं बाणार्तोदकं श्रीगुरवे नमः। ॐ ह्रीं इदं पुनराचमनीयं श्रीगुरवे नमः। आरात्रिकम् कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरात्रिकं समर्पयामि सद्गुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलिं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। ॐ अनेकजन्मसम्प्राप्तकर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्री गुरवे नमः। ॐ मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरो ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ॐ ईश्वरो गुरुरात्मेति मूर्तिभेदविवाहिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि।